अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी रशियादेशे अनुष्ठीयमानं ब्रिक्स इत्येतत् समूहवर्तिदेशानां 16-संख्याकं शिखरसम्मेलनं प्रासङ्गिकम् उपयोगि च प्रतिपादितवान्। तावत् ह्यः निशीथे प्रत्यागतः असौ स्वदेशम्। रक्षामन्त्री राजनाथ सिंहः अद्य चाणक्यरक्षासंवादसम्मेलनस्य कुर्यात् समुद्घाटनम्। सेनापक्षतः हरितप्रक्रमस्य कृत्रिमबुद्धिमत्तायाः आङ्किकीकरणस्य च प्रथमचरणस्य कुर्यादसौ समारम्भम्। दाना इत्याख्यः गम्भीरचक्रवातः अद्य रात्रिं यावत् ओडिशा-तटं स्पृशेत्। प्रबलझञ्झावातकारणात् तत्र तत्र जायमाना अस्ति अतिवृष्टिः। महाराष्ट्रनिर्वाचने कः कुर्यात् घटी इत्येतस्य निर्वाचनचिह्नस्य प्रयोगम् इत्येतस्मिन् विषये शरद पवार समूहस्य याचिकानुगुणम् उच्चतमन्यायालयेन क्रियेत वादश्रवणमद्य। अथ भारतीयं दलं न्यूजीलैंड दलं च अन्तरा स्पर्धात्रयसमन्वितायाः क्रिकेट निकषशृङ्खलायाः द्वितीयनिकषस्पर्धा पुणेनगरे अद्य प्रभृति क्रीड्येत। हॉकी क्रीडायां तावत् भारत जर्मनी देशयोः मध्ये क्रीडिता स्यात् द्वितीया स्पर्धा। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी रशिया देशे अनुष्ठीयमानं ब्रिक्स इत्येतत् समूहवर्तिदेशानां 16-संख्याकं शिखरसम्मेलनम् अत्यन्तं प्रासङ्गिकं च निरूपितवान्। तावत् तत्र सहभागं विधाय असौ ह्यः निशीथे एव स्वदेशं प्रति आगतः। तेन तत्र वैश्विकशीर्षनेतृत्वं सम्मिल्य विविधेषु महत्त्वपूर्णविषयेषु प्रासङ्गिक्यः चर्चाः विहिताः। ब्रिक्स इत्येतत् समूहवर्तिदेशानां 16-संख्याकस्य शिखरसम्मेलनस्य अनुषङ्गे कज़ाननगरे बहुकालात् पश्चात् ह्यः प्रधानमन्त्री नरेन्द्र मोदी चीनदेशस्य राष्ट्रपतिं शी जिनपिंग इत्येतं सम्मिल्य एतयोः मध्ये द्विपक्षस्तरीया वार्ता जाता। नेतृद्वयेन द्विपक्षीयसहयोगसम्बद्धेषु अनेकविषयेषु विस्तृतचर्चा कृता। प्रधानमन्त्रिणा पारस्परिकविश्वाससम्मानादिकं द्विपक्षीयसम्बन्धार्थं मार्गदर्शकत्वेन निरूपितम्। ध्यातव्यमस्ति यत् प्रायः 4 वर्षेभ्यः पश्चात् भारत-चीन-देशयोः मध्ये स्वीकृतानि यानि निर्धारितानि सीमवर्तिक्षेत्राणि सन्ति तानि एव स्वीकृत्य द्वयोः देशयोः सैन्यदले सीमसुरक्षार्थं सन्नद्धे भविष्यतः। तावत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः राष्ट्रपतेः शी जिनपिंग इत्येतस्य च मध्ये अनेकेषु महत्त्वपूर्णविषयेषु चर्चा जाता। प्रधानमन्त्री नरेन्द्र मोदी संयुक्त अरब अमीरात देशस्य राष्ट्रपतिं शेख मोहम्मद बिन जायद अल नाह्यान इत्येतं रशिया देशस्य कज़ाननगरे मिलितवान्। उभाभ्यां नेतृभ्यां भारत संयुक्त अरब अमीरात देशयोः व्यापकरणनीतिसहभागितायाः समीक्षा कृता। पश्चिमेशिया स्थित्यामपि विचारविनिमयः तावत् उभयोः मध्ये जातः। रक्षामन्त्री राजनाथ सिंह अद्य नवदिल्ल्याम् अन्ताराष्ट्रियस्य चाणक्यरक्षासंवादसम्मेलनस्य द्वितीयसंस्करणस्य उद्घाटनं कुर्यात्। 2 दिवसव्यापी एतत् सम्मेलनं व्यापकसुरक्षामाध्यमेन राष्ट्रनिर्माणार्थं विकासार्थं च सहयोगं कुर्यात्। तत्रैव हरितप्रक्रमस्य कृत्रिमबुद्धिमत्तायाः आङ्किकीकरणस्य च प्रथमचरणस्य समारम्भम् असौ कुर्यात्। महाराष्ट्र-झारखण्ड राज्ययोः निर्वाचनपरा नामाङ्कनप्रक्रिया निरन्तरं जायमाना अस्ति। महाराष्ट्रे महाविकास आघाडी इत्येतस्याः दलीयसंयुतेः 33 आसनेषु साम्प्रतमपि ऊहापोहस्थितिः अस्ति इति अवधातव्यम्।
महाराष्ट्र विधानसभा निर्वाचनार्थं शिवसेनादलपक्षतः शताधिकासनेषु प्रतिस्पर्धायाः विषये शिवसेनादलीयः नेता संजय राउत इत्यसौ उक्तवान् यत् देशः सर्वदा इच्छति स्म यत् शिवसेना शतकं समवाप्नुयात् इति। तेन एतद् विशेषतः क्रिकेट् क्रीडायां शतकस्य महत्वोल्लेखपुरस्सरं कथितम्। ये चाहता है कि शिवसेना सेंचुरी पार करे, सेंचुरी लगाए, और हमारे में सेंचुरी लगाने का दम है, अब लगाएंगे। मुंबई में क्रिकेट बहुत अच्छा खेला जाता है और देखा जाता है, और सेंचुरी को बहुत महत्व है। महाराष्ट्रे महाविकास अघाडी इत्येतस्यां दलीयसंयुत्यां जायमानं संघर्षविषयम् आश्रित्य एकनाथ शिंदे इत्येतस्य नेतृत्वयुतस्य शिवसेनादलस्य नेता डॉक्टर राजू वाघमारे इत्यसौ उक्तवान् यत् अस्माभिः 45 संख्याकानां प्रत्याशीनां सूची निर्गता, यत्र अधिकप्रत्याशिनः ते एव ये हिन्दुहृदयसम्राजः बालासाहेब ठाकरे इत्येतस्य समर्थनं कृतवन्तः आसन्। अथ 5 प्रत्याशिनः तु ते ये सर्वेक्षणानुगुणेन जनेच्छानुसारेण च नवनिर्वाचिताः सन्ति इति। 45 लोगों की जो सूची जाहिर की है उसमें बहुतांश अगर आप देखेंगे तो जो हमारे एमएलएज है, जो हमारे सर्वोच्च नेता शिंदे साहब के साथ, जिन्होंने शिंदे साहब को साथ दिया, जिन्होंने हिंदू हृदय सम्राट बाला साहब ठाकरे के विचारों को साथ दिया, जिन्होंने धर्मवीर आनंद दिघे के पूरे बर्ताव को साथ दिया, आज वही लोगों को शिंदे साहब ने वापस उम्मीदवारी दी है। हम ये दावे के साथ कहते हैं कि जैसा लोकसभा में हमारा स्ट्राइक रेट था, विधानसभा में उससे दुगना हमारा स्ट्राइक रेट होगा, क्योंकि लोकसभा में हमारा 47% था, तो ये टाइम हमारा स्ट्राइक रेट 90 तक जाने वाला है, इतनी बात पक्की है। बंगालखात्याम् उत्पन्नस्य दाना इत्येतस्य गम्भीरचक्रवातस्य कारणात् पश्चिमबंगाल ओडिशा राज्ययोः उच्चसञ्चेतनापरः सन्देशः प्रख्यापितं गतः अस्ति। अद्य रात्रिं यावत् 20 किलोमीटर संयुतस्य चक्रवातस्य एतस्य प्रवेशः ओडिशा राज्यस्य उत्तरवर्तितटीयभागेषु पश्चिमबंगालराज्यस्य च तटवर्तिभागेषु भवेत् इति अनुमीयमानमस्ति। ऋतुविज्ञानविशेषज्ञानाम् अनुसारेण दाना इत्याख्यः चक्रवातः ओडिशा तटस्य भीतरकनिका धमरा इत्येते क्षेत्रे आदौ प्रहरिष्यति। तावत् एतस्य चक्रवातस्य दुष्प्रभावं न्यूनीकर्तुम् ओडिशा पश्चिमबंगालराज्ययोः सर्वाः सन्नद्धताः जाताः सन्ति। चक्रवात दुष्प्रभावितक्षेत्रेभ्यः तावत् नागरिकाः निष्कास्यमानाः सुरक्षितस्थानेषु प्रापय्यन्ते। चक्रवातं एतमभिलक्ष्य ओडिसा राज्यस्य 14 तटवर्तिजनपदेषु ह्यः प्रभृति एव विद्यालयाः पिहिताः सन्ति। पश्चिमबंगालस्य च 9 संख्याकेषु तटीयजनपदेषु अपि ह्यः प्रभृति एव विद्यालयादयः पिहिताः सन्ति। एतदतिरिच्य दुष्प्रभावितक्षेत्रेषु सेवारतानि 150 संख्यातः अधिकानि रेलयानानि अपि न परिचाल्यमानानि सन्ति। भारतीयतटरक्षकबलं, राष्ट्रियापत्प्रतीकारबलं च तावत् उच्चसञ्चेतनायां भूत्वा दाना इत्याख्यचक्रवातकारणात् उत्पत्स्यमानायाः कस्याश्चिदपि आपत्कालिकस्थितेः विरुद्धं किं वा सर्वतः समुद्धारकार्यार्थं सर्वथा तत्परे आलक्ष्यते। केंद्रीय मंत्री डॉक्टर सुकांत मजूमदारः उक्तवान् यत् वक्फ बोर्ड इत्यत्र जायमानम् अन्यायं दूरीकर्तुं केन्द्रप्रशासनं तत्परम् अस्ति इति। सिलिगुडीनगरे प्रश्नस्य उत्तरे असौ प्रतिपादितवान् यत् यदा इस्लाममतस्य आयुः 14 वर्षसम्मितमेव तर्हि 15 वर्षपुरातनं मन्दिरं वक्फ बोर्ड इत्येतस्य सम्पत्तिरूपेण कथं स्वीक्रियमाणम् इति। एषु दिवसेषु दिल्ल्याः राष्ट्रियराजधानीक्षेत्रस्य च प्रदूषणविषयः निरन्तरं चर्चायामस्ति। अपरमहाधिवक्तृपदासीना ऐश्वर्या भाटी इत्यसौ न्यायालयं संसूचितवती यद् वायुगुणवत्ताप्रबन्धनायोगेन सम्बद्धनिर्देशानाम् अपरिपालनाय पञ्जाब हरियाणा राज्ययोः मुख्याधिकारिभ्यां कारणप्रख्यापकसूचनाः निर्गतीकृताः इति। एतदालक्ष्य द्वाभ्याम् एतदुत्तरणं सम्प्रस्तुतम्। तावदेतत् सर्वं समीक्ष्य प्रसन्नतां प्रकटयता उच्चतमन्यायालयेन उक्तं यत् अधिकारिविरुद्धं वादश्रवणं विधेयमासीत्, परन्तु भवत्पक्षतः कारणप्रख्यापकसूचनाः एव कथं सम्प्रेष्यमाणाः। उच्चतमन्यायालयेन एतदपि उक्तं यत् वायुगुणवत्ताप्रबन्धनायोगस्य सङ्घटनस्य वर्षत्रयानन्तरमपि राज्यानि न निर्देशमात्रम् अनुसरन्ति इति अविहा। वस्तुतः आयोगः राज्यानि च
प्रदूषणनिवारणविषये गम्भीरतया न आचरन्ति, कुत्सितराजनीतिं विहाय न किमपि जायमानमस्ति इति। इंडस्ट्रियल अल्कोहल अर्थात औद्योगिक मदिरायाः मद्यपदार्थत्वेन परिगणनं भवेत् न वा इत्येतस्मिन् प्रकरणे शीर्षन्यायालयस्य नवन्यायाधीशसमन्वितेन संविधानपीठेन 90+19-तमवर्षस्य स्वकीयः निर्णयः एव परिवर्तितः। विनूतने निर्णये 8 न्यायाधीशाः प्राधान्येन अङ्गीकृतवन्तः यत् इंडस्ट्रियल अल्कोहल इत्येतस्य उत्पादनं यद्यपि मद्यादिदुर्व्यसनेभ्यः न क्रियते तथापि एवंभूताः सर्वे अपि पदार्थाः मद्यश्रेण्यां समायान्ति। अतः राज्यप्रशासनानि एतत् सम्बद्धं नियन्त्रणम् अथ करस्वीकरणम् अपि कर्तुं शक्नुवन्ति। परं न्यायमूर्तिः वी नागरत्नस्य चिन्तनम् एतस्मिन् विषये भिन्नमस्ति। अतो उक्तवान् यत् केन्द्रप्रशासनमेव एतस्य नियामकत्वेन भवितुमर्हति इति। ध्यानास्पदमस्ति यत् इतः पूर्वं 90+19-तमे वर्षे 7 न्यायाधीशसमन्वितेन संविधानपीठेन सिन्थेटिक्स् एण्ड् केमिकल्स् लिमिटेड् वर्सेस् उत्तरप्रदेश इत्येतस्मिन् वादप्रकरणे उक्तमासीत् यत् मादकमदिरया तात्पर्यं केवलं पानयोग्यमदिरा इति स्वीकरणीयम्। अथ इंडस्ट्रियल अल्कोहल इत्येतस्य नियमनं राज्यप्रशासनानाम् अधिकारक्षेत्रे नास्ति इति। भाजपा इत्येतस्य दलस्य राष्ट्रीय महासचिवः तरुण चुघ इत्येषः जामिया मिल्लिया इस्लामिया इत्याख्ये विश्वविद्यालये दीपोत्सवकाले जातां हिंसाचरणपरां घटनां निन्दितवान्। असौ उक्तवान् यत् दीपावली भारतेन सह समस्तविश्वस्य पर्व अस्ति। अथ च स्वकीये एव देशे पर्वकाले एतादृश्यः अपराधप्रवृत्तयः कथमपि न स्वीकार्याः। सरदार वल्लभभाई पटेल वर्यस्य सार्धैकशततमीं जन्मजयन्तीम् आलक्ष्य सम्पूर्णे देशे वर्षद्वयं यावत् विशेषायोजनानि अनुष्ठास्यन्ते। एतस्मिन् विषये केन्द्रीयगृहमन्त्री अमितशाहः एक्स् इति जनसञ्चारमाध्यमेन संसूचितवान्। असौ तत्र लिखितवान् विश्वस्य सर्वतः दृढलोकतन्त्रेषु अन्यतमस्य लोकतन्त्रस्य स्थापनायाः मूले दूरदर्शिरूपेण सरदार पटेलवर्यस्य स्थायी रिक्तमस्ति। अथ कश्मीरतः लक्षद्वीपं यावत् भारतम् एकीकर्तुं तदीया महत्त्वपूर्णा अविस्मरणीया च भूमिका अस्ति। तस्य उत्कृष्टयोगदानस्य सम्माननार्थं भारतप्रशासनं प्रधानमन्त्रिणः नरेन्द्रमोदीवर्यस्य नेतृत्वे 24+2000 षड्विंशत्यधिक-2000 यावत् द्विवर्षात्मकैः राष्ट्रव्यापी समारोहैः सह तदीयां सार्धैकशततमीं जन्मजयन्तीम् आचरेत्। एषः उत्सवः तदीयोल्लेखनीयोपलब्धीनाम् ऐक्यभावनायाः च प्रमाणभूतः प्रतीकभूतः च भवेत् इति अवधातव्यम्। भारत न्यूजीलैंड दलयोः मिथः त्रिस्पर्धायुतायाः निकषशृङ्खलायाः द्वितीया स्पर्धा अद्य पुणेनगरे समारभेत। भारतीयदलं तावत् प्रथमायां निकषस्पर्धायां पराजयं सम्मुखीकृतवत् आसीत्। एतस्यां स्थित्याम् अद्य तावत् स्वीयान् पुरातनदोषान् समीकर्तुं प्रयतेत भारतीयं दलम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।